पंचसप्ततितमस्य गणतन्त्रदिवसस्य पूर्वसन्ध्यायाम् अद्य सायं 7:00 राष्ट्रपति पदासीना द्रौपदी मुर्मू राष्ट्रं सम्बोधयिष्यति। आकाशवाण्याः सर्वासु राष्ट्रियवाहिनीषु दूरदर्शनस्य च सर्वासु वाहिनीषु भविष्यति प्रसारणम्। प्रधानमंत्री नरेंद्र मोदी अद्य उत्तरप्रदेशस्य बुलंदशहर इत्यत्र 49,000,000,000 राशेः विकासपरियोजनाः, रेलमार्ग, तैल वातेन्धन नगरीय विकास आवास संबद्धाः नैकाः परियोजनाः राष्ट्राय समर्पयिष्यति प्रधानमंत्री। प्रधानमंत्री नरेंद्र मोदी अद्य जयपुरे फ्रांस देशस्य राष्ट्रपतिनः इमैनुअल मैक्रोन् इत्यस्य करिष्यति स्वागतम्। उभौ नेतारौ जंतर मंतर हवामहल इत्येतौ समेत्य ऐतिहासिकमहत्त्वस्य विभिन्नस्थलानां करिष्यतः यात्राम्। निर्वाचन आयोगस्य राष्ट्रसेवायाः 75 वर्षाणि पूर्णानि। मतदानम् इव नास्ति किमपि, मतदानं निश्चयेन करिष्यामः वयम् इति विषये देशे आचर्यते 14 राष्ट्रिय मतदाता दिवसः। राष्ट्रपति पदासीना द्रौपदी मुर्मू प्रदास्यति NVD पुरस्कारान्। उत्तरभारते नीहारस्य शीतलहर्याः प्रकोपः जायमानः अस्ति। सामान्य जनजीवनं भृशं प्रभावितं। दिल्ल्यामपि च राष्ट्रिय राजधानी क्षेत्रे दर्शिताभावः। रेल विमानसेवासु अपि प्रभावः। रूसस्य एकं सैन्यविमानं यूक्रेनस्य सीम्नि दुर्घटनाग्रस्तं अभवत्। विमाने यूक्रेनस्य 65 युद्धबन्धकान् समेत्य 74 जनानां मृत्युः। बन्धकानां प्रत्यावर्तनाय रूसस्य बेल्गोरेड् इत्यत्र गच्छतासीत् विमानम्। भारत इंग्लैंड दलयोः मध्ये पञ्चनिकषस्पर्धा श्रृङ्खलायाः अद्य प्रभृति प्रारम्भः। हैदराबादे खेलिष्यते प्रथमा स्पर्धा। विश्वनिकषप्रतियोगितायाः निर्णायकचक्रे स्थानमवाप्तुं प्रयतेत भारतीयं दलम्। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। राष्ट्रपति पदासीना द्रौपदी मुर्मू 15तमस्य गणतन्त्रदिवसस्य पूर्वसन्ध्यायाम् अद्य राष्ट्रं सम्बोधयेत्। राष्ट्रपतेः सम्बोधनं सायं 7:00 प्रसारितं स्यात्। आकाशवाण्याः सकलाभ्यः राष्ट्रियवाहिनीभ्यः अथ दूरदर्शनस्य सर्वासु वाहिनीषु राष्ट्रपति सम्बोधनं हिंदी आङ्ग्लभाषयोः प्रसारयिष्यते। दूरदर्शने राष्ट्रपतेः सम्बोधनस्य हिंदी आङ्ग्लभाषयोः प्रसारणानन्तरं दूरदर्शनस्य क्षेत्रीयवाहिनीद्वारा क्षेत्रीयभाषासु अपि एतत् सम्बोधनं प्रसारयिष्यते। तत्रैव आकाशवाणी द्वारा राष्ट्रपतेः सम्बोधनं सम्बद्धेषु क्षेत्रीयवाहिनीषु रात्रौ 9:30 क्षेत्रीयभाषासु प्रसारयिष्यते। प्रधानमंत्री नरेंद्र मोदी अद्य उत्तरप्रदेशस्य बुलंदशहरस्थलं गच्छेत्। सः तत्र प्रायः 19,000,000,000 अपि मुद्रायाः अनेकाः विकासपरियोजनाः राष्ट्राय समर्पयेत्। एताः परियोजनाः रेलमार्ग, तेल वातीन्धन नगर विकास आवास सन्निभेषु महत्वपूर्णैः क्षेत्रैः सम्बद्धाः सन्ति। अत्रान्तरे प्रधानमंत्री न्यू खुर्जा न्यू रेवाड़ी इति मध्ये मालगाड़ी इति वस्तुवाही रेलयानद्वयस्य विद्युतीकृतं खण्डं हरित ध्वज प्रदर्शन पुरस्सरं राष्ट्राय समर्पयेत्। युगपदेव प्रधानमंत्री मथुरा पलवल खण्ड चिपियाना बुजुर्ग दादरी खण्ड इत्येतस्य संयोजनपरं चतुर्थं मार्गपट्टिकामपि राष्ट्राय अर्पयेत्। प्रधानमंत्री नरेंद्र मोदी अद्य सायं जयपुरं गच्छेत्, यत्र सः फ्रांस देशस्य राष्ट्रपतेः इमैनुअल मैक्रोन् इत्येतस्य स्वागतं समाचरेत्। प्रधानमंत्री राष्ट्रपतिना इमैनुअल मैक्रोन् इत्यनेन समं नगरे जंतर मंतर हवामहल अल्बर्ट हॉल संग्रहालयान् समेत्य सांस्कृतिक ऐतिहासिक महत्त्वस्य विभिन्नेषु स्थानेषु गच्छेत्। प्रधानमंत्री नरेंद्र मोदी ह्यः नवदिल्ल्यां स्वीये आधिकारिकावासे गणतन्त्रदिवससमारोहस्य पदसञ्चलनकार्यक्रमे भागग्रहीतृभिः NCC NSS इत्येतयोः दलैः सह अन्यकलाकारैः सह च मिलितवान्। रक्षामंत्री राजनाथ सिंह समेत्य केन्द्रीय मंत्री अर्जुन मुंडा,
अनुराग सिंह ठाकुरः निशित प्रमाणिकः च एतस्मिन् अवसरे उपस्थिताः आसन्। तत्र कलाकारैः सांस्कृतिकं कार्यक्रमं प्रस्तुतम्। एतस्मिन् अवसरे प्रधानमन्त्री उक्तवान् यत् भवन्तः सर्वे अमृतवंशक्रमिणः सन्ति। भवताम् ऊर्जया एतस्मिन् अमृतकाले देशाय गतिः प्राप्ता। तेन उक्तं यत् अस्माकं सङ्कल्पः अस्ति यत् अमृतवंशानुक्रमस्य सर्वाणि स्वप्नानि पूर्णं भवेयुः। भवतां समक्षम् अवसराणां सम्भावनाः सन्ति। अगले 25 वर्ष देश के लिए, आपके भविष्य के लिए बहुत अहम है। हमारा संकल्प है कि आपकी इस अमृत पीढ़ी का हर सपना पूरा हो। हमारा संकल्प है कि आपकी अमृत पीढ़ी के सामने अवसरों की भरमार हो। हमारा संकल्प है कि अमृत पीढ़ी के रास्ते की हर बाधा दूर हो। जो अनुशासन, फोकस माइंडसेट और कोऑर्डिनेशन मुझे भी आपके परफॉर्मेंस में दिखा, वही अमृत काल के संकल्पों को पूरा करने का आधार है। अयोध्याधाम्नि मर्यादा पुरुषोत्तमस्य भगवतः श्रीरामस्य मन्दिरे प्राणप्रतिष्ठायाः कार्यक्रमः अभवत्। तत्रैव प्रयागराजे सिख समुदायस्य सदस्याः सिखतीर्थे पक्की संगत इत्यत्र गुरुवाण्याः आयोजनं कृतवन्तः। प्रयागराजे सिख समुदायस्य जनाः एकमेकं दीपं प्रज्वाल्य प्रकाशपर्व आचरितः। एतस्मिन् अवसरे महिला सिखसभायाः अध्यक्षया सम्पूर्ण देशवासिनः प्रदेशवासिनः च श्रीराममन्दिरस्य प्राणप्रतिष्ठायां शुभकामनाः वितरिताः। ग्रंथ साहिब जी में 6344 बार हरि का नाम आया है और 2163 बार राम का नाम आया है। तो अगर राम के मंदिर को राम मंदिर बना, उस पर प्राण प्रतिष्ठा की जा रही है, तो हम सिख इससे बहुत प्रसन्न हैं। अयोध्या में 550 वर्षों बाद जो भगवान श्री राम की प्राण प्रतिष्ठा हो रही, जिसमें देश ही नहीं पूरा दुनिया की लोग उसमें शामिल हो रहे हैं, उसी को देखते हुए गुरुद्वारा साहब में एक विशेष दीवान लगाया गया था जो 11 बजे से लेकर 12 बजे तक चला है। और उसमें लोगों ने बढ़ चढ़ के गुरबाणी का पाठ हुआ। कोई बोले राम राम, कोई खुदाए, कोई बोले अल्लाह, कोई किसाए, इसका पाठ हुआ। और सिखों के लिए बहुत आज गर्व का दिन है, क्योंकि सिखों के 10वें गुरु गुरु गोविंद सिंह जी ने जो सबसे पहले मुक्ति संग्राम किया था और वहाँ स्वतंत्रता का दीप जलाया था और वहाँ श्री राम की पूजा अर्चना हो रही थी कि सैकड़ों वर्ष से जो चीज़ कोई सरकार नहीं कर पाई, वो इस सरकार ने किया। तत्रैव उत्तरप्रदेशस्य अलीगढे अपि सिख समुदाये अत्यन्तम् उत्साहः अवलोकितः। सिख समुदायस्य जनैः गुरुवाणी उच्चारिता, अपि च शोभायात्रा अपि आयोजिता। फिनलैंड देशे आयोजिते व्याख्यानद्वये सम्बोधनार्थं डॉक्टर चन्द्रभूषण झाः आमन्त्रितः आसीत्। तत्र प्रथमं व्याख्यानं फिनलैंड देशस्य राजधान्यां हेल्सिंकी इत्यत्र स्थिते हेल्सिंकी इति विश्वविद्यालये दक्षिण एशिया अध्ययन विभागद्वारा आयोजितमासीत्, यत्र पत्रकारिता विषये सविशेषं प्रवदन् डॉक्टर झाः आधुनिकभारते संस्कृतम् इति विषये स्वीयविचारान् उपस्थितवान्। तत्रैव तुर्कुनगरे एकः अपरः कार्यक्रमः समायोजितं गतः। तुर्कुनगरम् अबो नाम्ना अपि अभिधीयते। एतत् नगरं फिनलैंड देशस्य प्रथमराजधानीत्वेन अथ सर्वपुरातननगरत्वेन प्रसिद्धमस्ति। तावत् अबो अकादमीति विश्वविद्यालयस्य धर्माध्ययन विभागेन व्याख्यानम् आयोजितमासीत्, यत्र वरिष्ठप्राध्यापकः प्रोफेसर मेन्स्ब्रू इत्येषः आधुनिकसंस्कृतसाहित्ये धर्मः इति विषये निजविचारान् प्रकाशितवान्। कालिदास संस्कृत विश्वविद्यालयस्य ज्ञानेश्वर भवनस्य अथ डॉक्टर कमलाकर तोतडे सभागारस्य उद्घाटनं जनवरी मासस्य 19 दिनाङ्के नागपुरस्य सांसदः श्री नितिन गडकरी कृतवान्। उद्घाटनसमारोहस्य अध्यक्षतां विश्वविद्यालयस्य कुलपतिः प्रोफेसर हरेराम त्रिपाठी वर्यः कृतवान्। अत्र कार्यक्रमे कालिदास संस्कृत विश्वविद्यालयस्य पूर्वकुलपतिपदासीना प्रोफेसर उमा वैद्यः अथ केन्द्रीय संस्कृत विश्वविद्यालयस्य मानद इति भूषितः कुलपतिः प्रोफेसर श्रीनिवास वरखेड़ी विशिष्टातिथित्वेन सहभागितां समाचरितवन्तौ।
अत्रावसरे सर्वादौ तावत् ज्ञानेश्वरभवनस्य लोकार्पणं सम्पन्नम्। श्रीनितिनगडकरी वास्तुशान्त्यवसरे सावत्सधेनु तुलसीपूजन यज्ञाहुतिः समर्पितवान्। अत्रावसरे स्वर्गीयः डॉक्टर कमलाकर तोतडे इत्यस्य तैलचित्रमपि अनावृतं गतम्। पारंपरिक अनुष्ठानस्य अनन्तरं वेदमन्त्रोच्चारणपुरस्सरं दीपप्रज्वलनं विहितं। ततः च श्री नितिन गडकरी कमलाकर तोतडे सभागारस्य उद्घाटनमपि कृतवान्। कार्यक्रमं सम्बोधयन् श्री नितिन गडकरी स्वीयभाषणे उक्तवान् यत् रामटेकस्थले स्थापितं सांस्कृतिकवैभवरूपम् एतत् भवनं सर्वविधेभ्यः शैक्षणिक सांस्कृतिक सामाजिक कार्यक्रमेभ्यः उद्घटितं स्यात्। सः उक्तवान् यत् कालिदास संस्कृत विश्वविद्यालयः संस्कृतभाषां लोकाभिमुखं समानेतुं विभिन्नरीत्या कार्यं करोति। भारतस्य निर्वाचनायोगः अद्य 14 राष्ट्रियमतदातृदिवसम् आमानयति। 14 राष्ट्रियमतदातृदिवसस्य विषयः अस्ति मतदानसमानं नास्ति किमपि, मतदानं निश्चयेन करिष्यामः वयम् इति। अत्रान्तरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः निर्वाचनायोगद्वारा नवदिल्ल्याम् आयोजयिष्यमाणे राष्ट्रियसमारोहे मुख्यातिथित्वेन भविष्यति। दिल्लीं समेत्य सम्पूर्णे अपि भारते शीतप्रकोपः प्रवर्धमानः अस्ति। अद्य प्रातःकालादेव दिल्लीक्षेत्रे निहारकारणेन दृश्यता शून्यमिता अस्ति। ऋतुविज्ञानविभागेन आगामि 5 दिनानि यावत् उत्तरप्रदेशे शीतप्रकोपस्य संचेतना प्रकाशिता अस्ति। अत्रान्तरे रेलयातायातेषु विमानगतिविधिषु अपि दुष्प्रभावः दृष्टिङ्गतः। केन्द्रीयप्रदूषणनियन्त्रणमण्डलस्य अनुसारं दिल्ल्यां वायुगुणवत्तासूचकाङ्कः 400 अतिक्रान्तः, यद्धि गम्भीरं श्रेणाक्रमस्य अस्ति। रूसस्य एकं सैन्यविमानं यूक्रेनदेशस्य सीम्नि दुर्घटनाग्रस्तम् अभवत्। विमाने यूक्रेनदेशस्य 65 युद्धबन्धकान् समेत्य 74 जनानां दुःखावहा मृत्युः अभवत्। ध्येयं यत् एतत् विमानं बन्धकानां प्रत्यावर्तनाय रूसदेशस्य बेल्गोरेड् इत्यत्र गच्छतासीत्। भारत-इंग्लैण्ड-दलयोः मध्ये पञ्चनिकषस्पर्धा शृङ्खलायाः अद्य प्रभृति प्रारम्भः भवेत्। अत्रान्तरे प्रथमा स्पर्धा हैदराबादे खेलिष्यते। एतस्याः विश्वनिकषप्रतियोगितायाः स्पर्धाशृङ्खलायां निर्णायकचक्रे स्थानम् अवाप्तुं भारतीयं दलं सर्वात्मना प्रयतेत। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।